ନମସ୍କାର ଆସନ୍ତୁ ପଢ଼ିବା ଶ୍ରୀକୃଷ୍ଣାଷ୍ଟକମ୍। ଜୟ ଶ୍ରୀକୃଷ୍ଣ। वासुदेवं सुतं देवं कंसचारुणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु। आसाति पुष्पसङ्कासं हारनूपुरशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुं। कोटिलालाकसंयुक्तं पूर्णचन्द्रनिभाननं विलासतकुण्डलधारं कृष्णं वन्दे जगद्गुरुं। मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बह्निपिच्छाभचूडाङ्गं कृष्णं वन्दे जगद्गुरुम्। उत्फुल्लपद्मपत्राक्षं नीलजीमूतसन्निभं दायवानशिरोरत्नं कृष्णं वन्दे जगद्गुरुम्। रुक्मिणीकेलिसंयुक्तं पीताम्बरं सुशोभितम् अवाप्तं तुलसीगन्धं कृष्णं वन्दे जगद्गुरुं। गोपिकानं कुचन्द्वन्दं कुङ्कुमाकितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं। श्रीवत्साकं महरस्मं वनमालाविराजितं शङ्खचक्रं धरं देवं कृष्णं वन्दे जगद्गुरुं। कृष्णाष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् कोटिजन्मं कृतं पापं स्मरणेन विनश्यति। जय श्रीकृष्ण।